श्री गुरुभ्यो नमः हरिः ॐ। श्रीमद् भागवतम कैंटो 11 जनरल हिस्ट्री चैप्टर 20 प्योर डिवोशनल सर्विस सरपासेस नॉलेज एंड डिटैचमेंट। उद्धव उवाच विदिश्च प्रतिषेधश्च निगमोहिश्वरस्य ते अपेक्षते रविन्दाक्ष गुणं दोषं च कर्मणां वर्णाश्रम विकल्पं च प्रतिलोमानुलोमजम् द्रव्यदेश वयकालान् स्वर्गं नरकमेव च गुणदोषविदा दृष्टिम् अन्तरेण वचस्तव निःश्रेयसं कथं नृणां निषेधविधिलक्षणम् पितृदेवमनुष्याणाम् वेदश्चक्षुस्तवेश्वर श्रेयस्त्वनुपलब्धेर्ते साध्यसाधनयोरपि गुणदोषविदा दृष्टिर् निगमात्तेन हि स्वतः निगमेनापवादश्च विदायाहिति ह भ्रमः। श्री भगवानुवाच योगास्त्रयो मया प्रोक्ता नृणां श्रेयो विदित्सया ज्ञानं कर्म च भक्तिश्च नोपायोऽन्योऽस्ति कुत्रचित् निर्भिन्नानां ज्ञानयोगो न्यासिनाम् इह कर्मसु हेष्व निर्भिन्नचित्तानां कर्मयोगस्तु कामिनां यद्रुच्चया मत्कतादौ जातश्रद्धस्तु यप्पुमान् न निर्भिन्नो नातिसक्तो भक्तियोगोऽस्य सिद्धिदः तावत्कर्माणि कुर्वीत न निर्विद्येत यावता मत्कता श्रवणादौ वा श्रद्धा यावन्न जायते स्वधर्मस्थो यजन्यज्ञैरनाशी काम उत्तव न याति स्वर्गनरकौ यद्यन्यन्न समाचरेत् अस्मिल्लोके वर्तमानः स्वधर्मस्थो न कशुचिः ज्ञानं विशुद्धमाप्नोति मद्भक्तिं पायदृच्छया स्वर्गिणोऽप्येतमिच्छन्ति लोकं निरयिणस्तता साधकं ज्ञानभक्तिभ्याम् उभयं तदा साधकम् नरस्वर्गतिं काङ्क्षेन् नारकीं वा विचक्षणः नेमं लोकं च काङ्क्षेत देहावेशात् प्रमाद्यति एतद्विद्वान् पुरा मृत्योरभवाय घटेतसः अप्रमत्त इदं ज्ञात्वा मर्त्यम् अप्यर्थसिद्धिदम् छिद्यमानं यमैर्येतैः कृतनीडं वनस्पतिं खगस्वघेतम् उत्सृज्य क्षेमं याति ह्यलम्पटः अहोरात्रैश्चिद्यमानं भुद्वायुर्भयवेपतुः
मुक्तसङ्गपरं बुद्ध्वा निरीह उपशाम्यति। नृदेहमाद्यं सुलभं सुदुर्लभं प्लवं सुकल्पं गुरुकर्णधारम् मयानुकूलेन नभस्वधेरितं पुमान् बबाब्धिं न तरेत् स आत्मा। यदारम्भेषु निर्विण्णो विरक्तः संयतेन्द्रियः अभ्यासेनात्मनो योगी धारयेत् अचलं मनः। धार्यमाणं मनो यर्हि प्राम्यत् आश्वनवस्थितम् अतन्द्रितोऽनुरोदेन मार्गेणात्मवशं नयेत्। मनोगतिं न विसृजेज चितप्राणो जितेन्द्रियः सत्त्वसम्पन्नया बुद्ध्या मन आत्मवशं नयेत्। एष वै परमो योगो मनसः सङ्ग्रह स्मृतः हृदयज्ञत्वमन्विच्छन् धम्यस्येवार्वतो मुहुः। सांख्येन सर्वभावानां प्रतिलोमानुलोमतः भवाप्ययावनुध्यायेन् मनो यावत् प्रसीदति। निर्विण्णस्य विरक्तस्य पुरुषस्योक्तवेदिनः मनस्त्यजति दौरात्म्यम् चिन्तितस्यानुचिन्तया। यमादिभिर्योगपतैरान्वीक्षिक्या च विद्यया ममार्चोपासनाभिर्वा नान्यैर्योग्यं स्मरेन्मनः। यदि कुर्यात् प्रमादेन योगी कर्म विगर्हितम् योगेनैव दहेत् अम्हो नान्यत्तत्र कदाचन। स्वे स्वेऽधिकारे या निष्ठा सगुणपरिकीर्तितः कर्मणां चाद्यशुद्धानां अनेन नियमकृतः। गुणदोषविधानेन सङ्गानां त्याजनेच्छया जातश्रद्धो मत्कतासु निर्विण्णः सर्वकर्मसु। वेददुःखात्मकान् कामान् परित्यागेऽप्यनीश्वरः ततो भजेत मां प्रीतः श्रद्धालुर्दृढनिश्चयः। जुषमाणश्च तान् कामान् दुःखोतर्कांश्च गर्हयन् प्रोक्तेन भक्तियोगेन भजतो मासकृन्मुनेः। कामा हृदया नश्यन्ति सर्वे मयि हृदि स्थिते। विद्यते हृदयग्रन्थिश्छिद्यन्ते सर्वसंशयाः क्षीयन्ते चास्य कर्माणि मयि दृष्टे किलात्मनि। तस्मान्मद्भक्तियुक्तस्य योगिनो वै मदात्मनः। न ज्ञानं न च वैराग्यं प्रायश्रेयो भवेद्यः। यत्कर्मभिर्यत्तपसा ज्ञानवैराग्यतश्च यत् योगेन दानधर्मेण श्रेयोभिरितरैरपि। सर्वं मद्भक्तियोगेन मद्भक्तो लभतेऽञ्जसा। स्वर्गापवर्गं मद्धाम कथञ्चित् यदि वाञ्छति। न किञ्चित् साधवो धीरा भक्ता ह्येकान्तिनो मम। वाञ्छन्त्यपि मया दत्तं कैवल्यम् अपुनर्भवम्।
नैरपेक्ष्यं परं प्राहुर् निःश्रेयसमनल्पकम् तस्मान् निराशिषो भक्तिर् निरपेक्षस्य मे भवेत् न मय्येकान्तभक्तानां गुणदोषोद्भवा गुणाः साधूनां समचित्तानां बुद्धे परमुपेयुषाम् एवमेतान् मया दृष्टान् अनुतिष्ठन्ति मे पतः क्षेमं विन्दन्ति मत्स्थानं यद्ब्रह्म परमं विदुः। हरिः ॐ तत्सत्।